श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ दशमोऽध्यायः श्रीभगवानुवाच भूय एव महाभा मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामिहितकाम्यया ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ दशमोऽध्यायः अथ अथ बेड अथ महाप्राण रस्व अथ दशमोध्यायः श्रीभगवानुवाच भूय एव महाबाहो भूय भू भु। महाप्राण दीर्घ अक्षरद श्लोक प्रारम्भ आगता भूय एव महाबाहो शृणु मे परमं वचः शृणु मे दीर्घ मे परमं वचः यत्तेऽहं तके तद्वत् यते इ हेक् बर्तु यत्तेऽहं हेक प्रीयमाणाय दयवि गमनसि പ്രിയമാണായ ഇല്ല ഏനെ പ്രീയ പ്രിദീർഘ ഇതെ പ്രിയമാണായ യത്തേഹം പ്രിയമാണായ വക്ഷി ഹിതകമ്യയാ വക്ഷ്യാമി ವಕ್ಷ್ಯಾಮಿ ಅರ್ಧಕ್ಷ ಪೂರ್ತೀಯ ಇದೆ ವಕ್ಷಾಮಿ ಇಲ್ಲ ಏನಿದೆ ಗಮನಿಸಿ ವಕ್ಷ್ಯಾಮಿ ಮುಂದಿನ ಶಬ್ದ ಹಿತಕಾಮ್ಯಯ ಈಗ ಈ ಚರಣದಲ್ಲಿ ಇನ್ನೊಂದು ಗಮನಿಸಬೇಕಾದ ವಿಷಯ ವಕ್ಷ್ಯಾಮಿ ಹಿತ ಈ ರೀತಿ ಮೀನ ದೀರ್ಘ ಮಾಡಬಾರ್ದು ನಲ್ಲಿ ಯಾ ದೀರ್ಘ ಮೀ ರಸ್ವ ಹೇಗ್ ಬರ್ಬೇಕು ಸರಿಯಾದ ರೀತಿ वक्ष्याम्यया नोड़ो पूर्ति श्लोक मत तो श्री भगवाच भूय एव महाबाहो शृणु मे परम वच ये हम प्रीयमाय वक्ष्याम्यया Rana, na